अथ अष्टनवतितमं दशकम् यस्मिन्नेतद्विभातं यत इदमभवद्येन चेदं यतत् योऽस्मादुत्तीर्णरूपः खलु सकलमिदं भासितं यस्य भासा यो वाचां दूरदूरे पुनरपि मनसा यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्णतस्मै नमस्ते जन्माथो कर्म नाम स्फुटमिह गुणदोषादिकं वा न लोकानामूतये यः स्वयमनुभजते तानि मायानुसारे बिभ्रच्छक्तिररूपोऽपि च वभात्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते नो न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्मजातिं गुणमपि सदसद्वापिते रूपमाहुः शिष्टं यत्स्यान्निषेधे सति निगमशतैर्लक्षणावृत्तितस्तत् कृच्छ्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते माया बिम्बितस्त्वं सृजसि महदहङ्कारतन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैरपि सकलजगत्स्वप्नसङ्कल्पकल्पं भूयः संहृत्य सर्वम् कमठ इव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते शब्दबृंहेति कर्मेत्यणुरिति भगवन् कालयित्यालपन्ति त्वामेकं विश्वहेतुम् सकलमयतया सर्वथा कल्प्यमानं वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभिधं तत्तु तत्त्वं प्रेक्षामात्रेण कृष्णतस्मै नमस्ते सत्त्वेनासत्तया वा न च खलु सदसत्वेन निर्वाच्यरूपा धत्ते या सावविद्या गुणफणिमतिवद्विश्वदृश्यावभासं विद्या त्वं सैव याता श्रुतिवचनलवैर्यत्कृपास्यन्दलाभे संसारण्यसद्यस्त्रुटनपरशुतामेति तस्मै नमस्ते भूषासु स्वर्णवद्वा जगति घटशरावादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुनाप्यद्वितीयं वपुस्ते स्वप्नद्रष्टुः प्रबोधे तिमिरलयविधौ जीर्णरज्जोश्च यद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत्कृष्ण तस्मै नमस्ते यद्भीत्योदेति सूर्यो दहति च दहनो वाति यद्भीताः पद्मजाद्याः पुनरुचितबलीनाहरन्तेनुकालम् येनैवारोपिताः प्राङ्जपदमपि च्या ते च्यावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्णकुर्मः त्रैलोक्यं भावयन्तम् त्रिगुणामयमिदम् त्र्यक्षरस्यैकवाच्यं त्रिशानामैक्यरूपं त्रिभिरपि निगमैर्गीयमानस्वरूपं तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरह योगभेदैर्भजे त्वा सत्यं शुद्धं विबुद्धं जयति तव वपुर्नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगणव्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधिमहिमोल्लासि निस्सङ्गाना मुनिना निरुपमपरमानन्दसान्द्रप्रकाशम् दुर्वारं द्वादशारं त्रिशतपरिमिलत् षष्टिपर्वाभिवीतं क्रूरवेगम् क्षणमनुजगदाच्छिद्य सन्धावमानम् चक्रन्ते कालरूपं व्यथयतु न तु मां त्वत्पदैकावलम्बम् विष्णोकारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघात् श्री हरी नमः